ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ತೀರ್ಥ ಸ್ವೀಕರಿಸುವಾಗ ಯಾವ ಮಂತ್ರ ಹೇಳಬೇಕು ಅಂತ ಹೇಳ್ತೇನೆ. ತೀರ್ಥ ಸ್ವೀಕರಿಸುವಾಗ ಈ ಮಂತ್ರವನ್ನು ಹೇಳುವುದ್ರಿಂದ ಭಕ್ತರಿಗೆ ಶುಭವಾಗ್ತದೆ, ಭಕ್ತರ ಸರ್ವರೋಗ ನಿವಾರಣೆಯಾಗ್ತದೆ, ಎಲ್ಲ ಪಾಪ ಶಮನವಾಗ್ತದೆ ಹಾಗೂ ಭಕ್ತರು ಅಕಾಲ ಮೃತ್ಯುವಿಗೆ ಗುರಿಯಾಗುವುದಿಲ್ಲ. ಈ ಮಂತ್ರವನ್ನು ಯಾವ ದೇವರ ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋದ್ರೂ ತೀರ್ಥ ಸ್ವೀಕರಿಸುವಾಗ ಹೇಳಿ. ಇದು ಎರಡು ಸಾಲಿನ ಸರಳವಾದ ಮಂತ್ರ. ಎಲ್ಲರೂ ಇದನ್ನು ಬಾಯಿಪಾಠ ಮಾಡಿ. ಮಂತ್ರ ಕೇಳುವ ಮುಂಚೆ ಯಾವ ದೇವರಿಗೆ ಎಷ್ಟು ಪ್ರದಕ್ಷಿಣೆ ಹಾಕಬೇಕು ಅಂತ ಹೇಳ್ತೇನೆ. ಇದ್ರ ಬಗ್ಗೆ ನಾರದ ಪುರಾಣ ಮತ್ತು ಕರ್ಮಲೋಚನ ಗ್ರಂಥಗಳ ಒಂದು ಶ್ಲೋಕದಲ್ಲಿ ಹೇಳಿದ್ದಾರೆ. ಶ್ಲೋಕ ಹೀಗಿದೆ: ಏಕಾ ಚಂಡ್ಯಾರವೇ ಸಪ್ತ ತಿಸ್ರಃ ಕಾರ್ಯಾ ವಿನಾಯಕೆ ಹರೇಶ್ಚತಸ್ರಃ ಕರ್ತವ್ಯಾ ಶಿವಸ್ಯಾರ್ಧ ಪ್ರದಕ್ಷಿಣಾ. ಇದ್ರ ಅರ್ಥ, ಚಂಡಿ ಅಥವಾ ದುರ್ಗಾದೇವಿಗೆ ಒಂದು ಪ್ರದಕ್ಷಿಣೆ, ರವಿ ಅಂದ್ರೆ ಸೂರ್ಯ ದೇವರಿಗೆ ಏಳು ಪ್ರದಕ್ಷಿಣೆ, ವಿನಾಯಕ ಅಂದ್ರೆ ಗಣಪತಿ ದೇವರಿಗೆ ಮೂರು ಪ್ರದಕ್ಷಿಣೆ, ಹರಿ ಅಂದ್ರೆ ವಿಷ್ಣು ದೇವರಿಗೆ ನಾಲ್ಕು ಪ್ರದಕ್ಷಿಣೆ ಹಾಗೂ ಶಿವಲಿಂಗಕ್ಕೆ ಅರ್ಧ ಪ್ರದಕ್ಷಿಣೆ ಹಾಕಬೇಕು ಅಂತ. ನಾಳೆ ಶ್ರಾವಣ ಸೋಮವಾರ. ಹಾಗಾಗಿ ನಾಳೆ ಶಿವದೇವರಿಗೆ ಅರ್ಧ ಪ್ರದಕ್ಷಿಣೆ ಯಾಕೆ ಹಾಕಬೇಕು ಮತ್ತು ಶಿವಲಿಂಗಕ್ಕೆ ಅಭಿಷೇಕ ಮಾಡುವ ಸರಿಯಾದ ರೀತಿಯನ್ನು ಹೇಳಿಕೊಡ್ತೇನೆ. ನಾಳಿನ ವಿಡಿಯೋವನ್ನು ನೋಡಿ. ನಾಳೆ ನಾಗರ ಪಂಚಮಿ ಕೂಡ ಹೌದು. ಹಾಗಾಗಿ ನಾಳೆ ಎಲ್ಲ ದೋಷ ನಿವಾರಿಸುವ ಹಾಗೂ ಎಲ್ಲ ಕಾರ್ಯದಲ್ಲಿ ಜಯ ತಂದುಕೊಡುವ ನಾಗದೇವರ ಸಣ್ಣ ಸ್ತೋತ್ರವನ್ನು ಹೇಳ್ತೇನೆ. ಖಂಡಿತವಾಗಿ ಆ ವಿಡಿಯೋ ಕೂಡ ನೋಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಶ್ರಾವಣ ಶನಿವಾರದಂದು ಯಾವ ದೇವರ ಪೂಜೆ ಮಾಡಬೇಕು ಅಂತ. ಇದಕ್ಕೆ ಉತ್ತರ ವೆಂಕಟರಮಣ ದೇವರು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟ ಒಬ್ಬರ ಹೆಸರು ಸೀತಾರಾಮ್ ನಟೇಶ್. ಸೀತಾರಾಮ್ ಅವರೇ, ಭಕ್ತಿ ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಶ್ರಾವಣ ಮಾಸದಲ್ಲಿ ಯಾವ ದೇವರನ್ನು ವಿಶೇಷವಾಗಿ ಪೂಜಿಸಬೇಕು? ಎ ಗಣಪತಿ ದೇವರು, ಬಿ ಪಾರ್ವತಿ ದೇವಿ, ಸಿ ಶಿವದೇವರು, ಡಿ ವಿಷ್ಣು ದೇವರು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಕೇಳುವ. 108 ಬಾರಿ ಕೇಳಿದಾಗ ಮಂತ್ರ ತಾನಾಗಿಯೇ ಬಾಯಿಪಾಠ ಬರ್ತದೆ. ಮಂತ್ರದ ಜೊತೆ ಅದರ ಅರ್ಥ ಕೂಡ ಹಾಕಿದ್ದೇನೆ. ಮಂತ್ರ ಕೇಳುವ ಮುಂಚೆ "ಓಂ ವಿಷ್ಣವೇ ನಮಃ" ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಈ ರೀತಿಯ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋಗಾಗಿ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನ ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ಅಕಾಲ ಮೃತ್ಯುಹರಣಂ ಸರ್ವವ್ಯಾಧಿ ನಿವಾರಣಂ ಸಮಸ್ತ ಪಾಪಶಮನಂ ವಿಷ್ಣುಪಾದೋದಕಂ ಶುಭಂ. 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 ಅಕಾಲ ಮೃತ್ಯುಹರಣಂ ಸರ್ವವ್ಯಾಧಿ ನಿವಾರಣಂ ಸಮಸ್ತ ಪಾಪಶಮನಂ. विष्णुपादोदकं शुभम्। अकालमृत्युहरणं सर्वव्याधिनिवारणं समस्तपापशमनं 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 विष्णुपादोदकं शुभम्। अकालमृत्युहरणं सर्वव्याधिनिवारणं समस्तपापशमनं। विष्णुपादोदकं शुभम्। अकालमृत्युहरणं सर्वव्याधिनिवारणं समस्तपापशमनं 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 विष्णुपादोदकं शुभम्। अकालमृत्युहरणं सर्वव्याधिनिवारणं समस्तपापशमनं। विष्णुपादोदकं शुभम्। अकालमृत्युहरणं सर्वव्याधिनिवारणं समस्तपापशमनं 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 विष्णुपादोदकं शुभम्। ಧನ್ಯವಾದಗಳು.